पितृस्तुति। नमो पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमो सदा आशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः सम्भवानियं धर्मेऽर्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोमजपादीन् यस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैतुल्यं तस्मै पित्रे नमो नमः फलश्रुतिः इदं स्तोत्रं पितृः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातुर्धाय पितृश्राद्धदिनोऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्मण्याधार्वति। ॐ